सरस्वती नृत्यतु वाचि में सदा। सुप्रभातम, स्वागतम, शुभ स्वागतम सर्वेभ्यः छात्रेभ्यः। दशमी कक्षायाः शेमुषी पाठ्यपुस्तके नवमः पाठः सूक्तयः। एताः सूक्तयः तिरुवळ्ळुवर् महोदयेन रचिताः तिरुक्कुरळ् इत्यस्मात् सङ्कलिताः सन्ति। पिता यच्छति पुत्राय बाल्ये विद्याधनं महत्, पितास्य किं तपस्तेपे इत्युक्तिः तत्कृतज्ञता। अवक्रता यथा चित्ते तथा वाचि भवेद् यदि, तदेवाहुः महात्मानः समत्वमिति तथ्यतः। त्यक्त्वा धर्मप्रदां वाचं परुषां योऽभ्युदीरयेत्, परित्यज्य फलं पक्वं भुङ्क्ते पक्वं विमूढधीः। विद्वांस एव लोकेऽस्मिन् चक्षुष्मन्तः प्रकीर्तिताः, अन्येषां वदने ये तु ते चक्षुनामनि मते। यत्प्रोक्तं येन केनापि तस्य तत्त्वार्थनिर्णयः कर्तुं शक्यो भवेद्येन स विवेक इतीरितः। वाक्पटुर्धैर्यवान् मन्त्री सभायामप्यकातरः, स केनापि प्रकारेण परेर्न परिभूयते। य इच्छत्यात्मनः श्रेयः प्रभूतानि सुखानि च, न कुर्यादहितं कर्म स परेभ्यः कदापि च। आचारः प्रथमो धर्मः इत्येतत् विदुषां वचः, तस्मात् रक्षेत् सदाचारं प्राणेभ्योऽपि विशेषतः। अद्य एतस्य सन्धिच्छेदं समासम् इत्यादीनि पश्यामः। प्रथमं तावत् सन्धयः। पितास्य, पिता अधिकम् अस्य पितास्य। तपस्तेपे, तपः अधिकं तेपे, तपस्तेपे विसर्गसन्धिः। इत्युक्तिः, इति अधिकम् उक्तिः, इत्युक्तिः यण्सन्धिः। उक्तिस्तत्कृतज्ञता, उक्तिः तत्, उक्तिस्तत् विसर्गसन्धिः। एवमेव भवेद्यदि, भवेत् अधिकं यदि, भवेद्यदि व्यञ्जनसन्धिः। तदेवाहुः, तत् अधिकम् एव, तदेव, तदेव अधिकम् आहुः, तदेवाहुः। योऽभ्युदीरयेत्, यः अधिकम् अभ्युदीरयेत्, योऽभ्युदीरयेत् पूर्वरूपसन्धिः। अभ्युदीरयेत् इत्यत्र अभि अधिकम् उदीरयेत्, अभ्युदीरयेत्। भुङ्क्ते पक्वम्, अत्र भुङ्क्ते अधिकम् अपक्वम्, भुङ्क्ते अधिकम् अपक्वम् इति भवति। विद्वांस एव, अत्र विद्वांसः अधिकम् एव, विद्वांस एव विसर्गलोपः अस्ति। लोकेऽस्मिन्, लोके अधिकम् अस्मिन्, लोकेऽस्मिन्। चक्षुर्नामनि, चक्षुः अधिकं नामनि, चक्षुर्नामनि इति भवति। केनापि प्रोक्तं, प्र अधिकम् उक्तं प्रोक्तं। केनापि, केन अधिकम् अपि, केनापि सवर्णदीर्घसन्धिः। तत्त्वार्थनिर्णयः, तत्त्व अधिकम् अर्थनिर्णयः। शक्यो भवेत्, शक्यः भवेत्। भवेत् अधिकं येन, भवेद्येन। सविवेक, सः अधिकं विवेकः, सविवेकः विसर्गस्य लोपः। इतीरितः, वेरी इम्पार्टेण्ट्, इतीरितः, इति अधिकम् ईरितः, ईरितः नाम कथितः। वाक्पटुर्धैर्यवान्, वाक्पटुः अधिकं धैर्यवान्। अप्यकातरः, अपि अधिकम् अकातरः। केनापि, केन अधिकम् अपि। परैर्न,
परैः अधिकं न। य इच्छत्यात्मनः, यः अधिकम् इच्छत्यात्मनः, इच्छति अधिकम् आत्मनः, इच्छत्यात्मनः। सुखानि च न कुर्यादहितं, कुर्यात् अधिकम् अहितं। सपरेभ्यः, सः अधिकं परेभ्यः, कदापि कदाधिकम् अपि। प्रथमो धर्मः, प्रथमः धर्मः। इत्येतत्, इति अधिकम् एतत्। एवं विदु सदाचारं, सत् अधिकम् आचारं। प्राणेभ्योऽपि, प्राणेभ्यः अधिकम् अपि। एवम् अस्य पाठस्य अन्तिमः अभ्यासः अस्ति समासाः। तत् पूरयामः अद्य वयम्। अधस्तावत् समस्तविग्रहाः दीयन्ते, तेषां समस्तपदानि पाठाधारेण धीयन्ताम्। तत्त्वार्थस्य निर्णयः, अत्र पश्यन्तु षष्ठी तत्पुरुषः अस्ति। तत्त्वार्थस्य इत्यत्र मूलशब्दः तत्त्वार्थ, तत्त्वार्थ अधिकं निर्णयः, तत्त्वार्थनिर्णयः इति भवति। वाचिपटुः, वेरी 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 इम्पार्टेण्ट्। वाचि इति सप्तमी विभक्ति एकवचनं, तस्मात् सप्तमी तत्पुरुषसमासः। वाचि इत्यस्य मूलशब्दः अस्ति वाक्, वाक् वाचौ वाचः। वाचिपटुः, वाक् इति मूलशब्दः, तस्मात् वाक्पटुः। धर्मं प्रददाति इति तां धर्मप्रदाम्, उपपद तत्पुरुषसमासः। प्रद, प्र इति उपसर्गः, द इति धातुः, द इति धातुः ददाति इति भवति खलु। एवं सर्वदा, सर्वं ददाति इति सर्वदा इति भवति। एवमेव जयप्रदा, भवन्तः श्रुतवन्तः स्युः, जयं प्रददाति इति जयप्रदा। मोक्षप्रदा, मोक्षं प्रददाति इति मोक्षप्रदा। शान्तिप्रदा, शान्तिं प्रददाति इति शान्तिप्रदा इति भवति। न कातरः, न कातरः नै तत्पुरुषसमासः। न कातरः अकातरः। यदा व्यञ्जनं भवति तदानीं न स्थाने अ आगच्छति। यदि अत्रैव यदि स्वरः भवति तर्हि तत् अन् इति भवति। न उत्तमः अनुत्तमः, न उपमा अनुपमा इत्यादिवत्। न हितं, किं भवति? अहितं, न हितम् अहितं। महान् आत्मा येषां ते, महात्मानः, महान् आत्मा येषां ते महात्मानः। एवमेव विमूढधीः यस्य, सः वेरी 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 इम्पार्टेण्ट्। वाक्पटुः and विमूढधीः is very very important. Vimudha, see, dhi shabda means it is in strilinga, that's why it also has become in strilinga. Vimudha dhihi yasya saha vimudha dhihi. अवगतम्? इदानीं वयम् एतस्य सम्पूर्णपाठस्य प्रत्ययान् पश्यामः। पिता यच्छति पुत्राय बाल्ये विद्याधनं महत्। अत्र पश्यन्तु, विद्याधनम् इत्यस्य महत् इति विशेषणं। तपस्तेपे इत्युक्तिः तत् कृतज्ञता, कृतज्ञता, कृतज्ञ अधिकं तल् प्रत्ययः, कृतज्ञाधिकं तल् प्रत्ययः। अवक्रता, अवक्र अधिकं तल् प्रत्ययः। अवक्रता, अवक्र अधिकं तल् प्रत्ययः। समत्वं, सम अधिकं त्व प्रत्ययः। त्यक्त्वा, त्यज् अधिकं त्व प्रत्ययः।
परित्यज्य परि अधिकं तेज अधिकं ल्यप् प्रत्ययः चक्षुष्मन्तः वेरी इंपॉर्टेंट चक्षु अधिकं मतु प्रत्ययः प्रकीर्तिताः अत्र प्र अधिकं कीर्त् अधिकं त क त क and त प्रत्ययः प्रोक्तम् इत्यत्रापि प्र अधिकं वद् अधिकं त प्रत्ययः कर्तुं कृ अधिकं तुमुन् प्रत्ययः ईरितः ईरधिकं त प्रत्ययः धैर्यवान् धैर्य अधिकं मतु प्रत्ययः एवं प्रत्ययाः सन्ति अस्माभिः अस्य पाठस्य सन्धयः अधीताः समासाः अधीताः एवं प्रत्ययाः च अधीताः सन्ति एतेन अस्य वर्षस्य विशेषतया कोरोना वर्षस्य दशमकक्षायाः सर्वेपि पाठाः सम्पन्नाः वर्तन्ते इतः परं वयं पुनरावृत्तिम् अथवा व्याकरणांशान् अध्येष्यामः. My dear students, with this we have come to the end of this syllabus. From now we will discuss the revision or the grammar points. So you should be very careful. Each word in the class 10th board exam is very important. So you must study very carefully. Any doubts, anytime you are most welcome. But please ask doubts in WhatsApp so I can write and solve your problems. And most of the time I will be busy in preparing the videos during the class hours. भवतु शुभदिनं भवतु अनुदिनं सर्वे गृहे एव तिष्ठन्तु स्वस्थाः जीवन्तु यावत् शक्यं भवन्तः यद्यत् पठन्ति तत् संस्कृतेन किञ्चित् लिखितुं प्रयत्नं कुर्वन्तु तेन भाषाशुद्धिः सम्पद्यते भवतां शब्दसम्पत्तिः वर्धते च धन्यवादाः